देवी नारायणीयं दशकं 34। स्वर्वासिभिर्गौतमकीर्तैरुच्चैः गीतासभासु त्रिदशैः सदेति आकर्ण्यदेवर्षिमुखात् कृतज्ञा द्विजा बभूवो किल सैर्ष्यचित्ताः तैर्मायया सन्नमृतिकृता गौः सा प्रेषिता गौतमहोमशालाम् अगान्मुनेर्जुह्वत एव वह्नौ हुङ्कारमात्रेण पपातचोर्व्याम् हता गौरिह गौतमेनेति उच्चैर्द्विजाप्रोच्य मुनिं निनिन्दुः सचेतकोपप्रलयानलाभः तान् रक्तनेत्र प्रशपन्नुवाच व्रतेषु यज्ञेषु निवृत्तिशास्त्रेषु अपि द्विजावो विमुखत्वमस्तु निषिद्धकर्माचरणे रतास्त स्त्रियप्रजावोऽपि तथा भवन्तु सत्सङ्गमो मास्तु जगज्जनन्याः कथामृते वो न रतिः खलु स्यात् पाषण्डकापालिकवृत्तिपापैः पीडा भवेद्वो नरकेषु नित्यम् उक्त्वैव मार्यो मुनिरेत्य गायत्री आख्यां कृपार्द्रां भवतीं न नाम त्वमातदुग्धं भुजगाय दत्तं धातुः सदानर्तदमेव विद्धि सदेदृशि कर्मगतिर्महर्षे शान्तिं भजस्वं तप एव रक्ष मा कुप्यताम् एवं ऋषिर्निशम्य महानुतापार्द्रमना बभूव शप्ताद्विजा विस्मृतवेदमन्त्र लब्ध्वा विवेकं मिलिता मुनिं तं प्राप्ता प्रसीदेति मुहुर्वदन्तो नत्वात्र पानम्रमुखा अतिष्ठन् कृपार्द्रनेत्रो मुनिरागनस्यान् मृषा वचो मे नरके वसेत जायेत विष्णुर्भुवि कृष्णनाम वन्देत तं शापविमोचनार्थं स्वपापमुक्त्यर्थम् अनन्तशक्तिं देवीं सदा ध्यायत भक्तिपूताः सर्वत्र भूयात् शुभमित्युदीर्य गायत्री दद्यो भवतीं महर्षिः मुञ्चानि मा वाक्षरमन्यचित्ते कृतज्ञता मास्तु ममान्तरङ्गे निन्दानि मा सज्जनमेष भीतो भवानि पापाद्वरदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 35। भाग्योदये त्रीणि भवन्ति नूनं मनुष्यता सज्जनसङ्गमश्च त्वदीयमाहात्म्यकथाश्रुतिश्च यतः पुमास्त्वत्पदभक्तिमेति ततः प्रसीदस्य किलार्थकामान् भक्तस्य यच्छस्य भयं च मातः क्षमां कृतागस्सु करोषि चार्योः अन्योन्यवैरं शमयस्य नीह दुष्कीर्तिभीत्या पृतया कुमार्या त्यक्तं तटिन्यां सुतमर्कलब्धं सम्प्रार्थिता त्वं परिपालयन्ती प्रादर्शयस्वं करुणाप्रवाहम् सुतान् कुरुक्षेत्ररणे हतान् स्वान् दिदृक्षवे मातृगणाय कृष्णः सम्प्रार्थितस्त्वत्करुणाभिषिक्तः प्रदर्श्य सर्वान् समतोषयच्च
वणिक् सुशीलः खलु नष्टवित्तो व्रतं चरन् प्राङ्नवरात्रमार्यग त्वां देवि सम्पूज्य दरिद्रभावान् मुक्तक्रमाद्वित्तसमृद्धिमाप देवद्रुहो देविरणे त्वयैव दैत्याहता गर्हितधर्मशास्त्राः प्रह्लादमुख्यान् असुरान् स्वभक्तान् देवां च सन्त्यक्तरणानकार्षीये पुरन्दरे पापतिरोहिते तत् स्थानादिरूढान् नहुषात् स्मरार्तात् भीता शशी त्वां परिपूज्य दृष्ट्वा पतिं क्रमात् भीतिविमुक्तिमाप शप्तो वसिष्ठेन निमिर्विदेहो भूत्वापि देवी त्वदनुग्रहेण ज्ञानं परं प्राप निमे प्रयोगात् निमेषिणो जीवगणा भवन्ति हा भार्गवा लोभविकोपचित्तैः प्रपीडिताहैहयवंशजातैः हिमाद्रिमाप्ता भवतीं प्रपूज्य प्रसाद्य भीते खलु मुक्तिमापुः दस्रौ युवानं च वनं पतिं च समानरूपानभिदृश्य मुग्धा सती सुकन्या तव संस्मृताय भक्त्या प्रसादात् स्वपतिं व्यजानात् सत्यव्रतो विप्रवधूं प्रसह्य हर्ता निरस्तो जनकेन राज्यात् वसिष्ठशब्दोऽपि तव प्रसादात् राज्येऽभिषिक्तो तदिवं गतश्च हा हा हरिश्चन्द्रनृपो विपत्सु मग्नः शताक्षीं परदेवतां त्वां संस्मृत्य सद्य स्वविपन्निवृत्तः कारुण्यतस्ते सुरलोकमाप अगस्त्यपूजां परिगृह्य देवी विभासि विन्ध्याद्रिनिवासिनी त्वं द्रक्ष्ये कदा त्वां मम देहि भक्तिं कारुण्यमूर्ते सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 36। त्वमेव मूल प्रकृतिस्त्वमात्मा त्वमस्य रूप बहुरूपिणी च दुर्गा च राधा कमला च सावित्री आख्या सरस्वत्यपि च त्वमेव दुर्गा जगद्दुर्गतिनाशिनी त्वं श्रीकृष्णलीला रसिकासि राधा शोभास्वरूपासि गृहादिषु श्रीये विद्यास्वरूपासि सरस्वती च सरस्वतीह गुरुशापनष्टां त्वं याज्ञवल्क्याय ददात विद्यां त्वामेव वाणी कवचं जपन्तः प्रसाद्य विद्यां बहवो दिजग्मुगो त्वं देवी सावित्र्यभिधां ददासि प्रसादतस्ते खलु वेदमातुः लेभे नृपालोऽश्वपतिस्तनूजां नाम्ना च सावित्र्य भवत् किलैष सा सत्यवन्तं मृतमात्मकान्तम् आजीवयन्ती श्वशुरं विधाय दूरीकृतान्ध्यं तनयानसूत यमाद्गुरोराप च धर्मशास्त्रं स्कन्दस्य पत्नी खलु बालक अधिष्ठात्री च षष्ठीति जगत्प्रसिद्ध त्वं देवसेनाधनदाधनानाम् अपुत्रिणां पुत्रसुखं ददासि सत्कर्मलब्धे तनये मृते तु प्रियव्रतो दूयत भक्तवर्यग
तं जीवयित्वामृतमस्य दत्त्वा स्वभक्तवात्सल्यमदर्शयस्त्वं त्वमेव गङ्गा तुलसीधरा च स्वाहा स्वधा त्वं सुरभिश्च देवी त्वं दक्षिणा कृष्णमयी च राधा ददासि राधामय कृष्णतां च त्वं ग्रामदेवी नगरादिदेवी वनाधिदेवी गृहदेवता च सम्पूज्यते भक्तजनैश्च या सा त्वमेवसि महानुभावे यद्यत् श्रुतं दृष्टमपि स्मृतं च तत्तत्त्वदीयं हि कलांशजालं न किञ्चनास्त्येव शिवे त्वदन्यदे भूयोऽपि मूलप्रकृते नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 37। पुरा करिस्त्वां किल सात्विकेन प्रसादयामास मखेन देवी सुरेषु तं श्रेष्ठतमं च कर्त स तेन सर्वत्र बभूव पूज्यः अधर्मवृद्धिश्च यदा त्रिलोके धर्मक्षयश्चापि तदा भवत्या धर्मं समुद्धर्तुमधर्मवृद्धं मार्ष्टुं च देव्येश नियुज्यते हि स ईड्यते सर्वत एव सर्वैः पत्न्या च भूतैश्च समं गिरीशः इळावृते अपूरुषसन्निधाने सङ्कर्षणाख्यं भजते मुरारिं तमेव भद्रश्रवसो हयास्यं भद्राश्ववर्षे मुनयस्तुवन्ति प्रह्लाद उच्चैर्हरिवर्षवासी विश्वार्तिशान्त्यै नृहरिं च नौति श्रीकेतुमाले खलु कामरूपं तं रम्यके मत्स्यतनुं मनुश्च हिरण्मये कूर्मशरीरभाजं स्तुवन्ति नारायणमर्यमा च महावराहं कुरुषूतरेषु भूराघवं किं पुरुषे हनुमान् तं नारदो भारतवर्षवर्ती नरं च नारायणमाश्रयन्ते सत्कर्मभूमेर्भरतस्य राज्यं सन्त्यत्र वैकुण्ठकथैकसक्ताः तीर्थानि पुण्याश्रमपर्वताश्च जन्मात्र देवा स्पृहयन्त्यजस्रं प्रह्लादपौत्रसुतलाधिवासः सुरक्षितश्चात्मनिवेदनेन वार्धक्यरोगक्लमभीतिमुक्तो महाबलिर्वामनमेव नौति सहस्रशीर्षशिरसा ददत्क्ष्मां हलिहरेस्तामसमूर्ति आर्यैः संस्तूयमानः सह नागकन्यैः पातालमूले च सलीलमास्ते विचित्ररूपं जगतां हिताय सर्वे स्तुवन्त्यच्युतमिद्धभक्त्या येनं कुरु त्वं वरदानदक्षं मातः कृपार्द्रे वरदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। जय आदिपराशक्ति की जय।